अवधूत चिंतन श्री गुरुदेव दत्त श्री स्वामी समर्थ नमस्कार स्वामी भक्तान भक्तानू आज हा व्हिडिओ तुमच्यासमोर येणे केवळ योगायोग नाही तर स्वामींनी हा मंत्र ऐकण्यासाठी तुमची आज निवड केलेली आहे भक्तानू स्वामी तुम्हाला सांगत आहे भिवू नकोस मी तुझ्या पाठीशी आहे असा डगमगून आता तुला चालणार नाही आज हा मंत्र ऐकून तर बघ तुझी सर्व संकटे दुःख दूर करण्यासाठी मी आलेलो आहे स्वामींचा हा मंत्र खूप प्रभावी व शक्तिशाली आहे त्यामुळे भक्तानू आज या मंत्राकडे दुर्लक्ष करू नका सर्व अडचणीवर मात करण्यासाठी हा मंत्र एकदा ऐकून तर बघा स्वामींच्या कृपेने सर्व संकटे दुःख नष्ट होतील इतका प्रभावी व शक्तिशाली मंत्र आज आम्ही तुम्हाला सांगणार आहे त्यामुळे भक्तानू आज हा मंत्र एकशे आठ वेळा नक्की ऐका तुम्हालाही या मंत्राची प्रचिती आल्याशिवाय राहणार नाही चला तर मग भक्तानू या मंत्राला सुरवात करूया अवधूत चिंतन श्री स्वामी समर्थाय नम अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अह दूत समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री समर्थाय नमः अह दूत समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अव दूत स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अहदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अह श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अव दूत स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अहदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अहदूत चिन्तनश्री समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अहदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनस्त्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अहदूत चिन्तनश्री समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री समर्थाय नमः अह दूत समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अह दूत स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अहदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः hmm. अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अहदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री समर्थाय नमः अह दूत समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनस्त्री समर्थाय नमः अवदूत चिन्तनस्त्री समर्थाय नमः अव दूत समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अहदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अहदूत चिन्तनश्री समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री समर्थाय नमः अहदूत चिन्तनस्त्री समर्थाय नमः अवदूत चिन्तनश्री समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अहदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अव दूत स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अहदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अहदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अहदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अह दूत स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अव दूत स्वामी समर्थाय नमः अहं दूतचिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अहदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अहदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अहदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः अवदूतचिन्तनश्री स्वामी समर्थाय नमः अवदूत चिन्तनस्त्री स्वामी समर्थाय नमः अहदूत चिन्तनस्त्री स्वामी समर्थाय नमः अवदूत चिन्तनश्री स्वामी समर्थाय नमः श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः अवदूत श्री स्वामी समर्थाय नमः आउदूत चिंतन श्री स्वामी समर्थाय नमः अूत चिंतन श्री स्वामी समर्थाय नमः